श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ॐ श्रीवाराही देवताभ्यो नमो नमः। शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञप्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयप्रहरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रणवकाले जम्बोद्धेते भरतवर्षकटिकण्डे नीरोहदक्षिणदिग्भागे श्रीशैलस्य वाग्मीप्रदेशे कृष्णागोधावनयोः मध्यप्रदेशे श्रीमन्महागणाधिपतिदेवता श्रीवाराही देवतापाशरणारविघ्नसंहितौ स्मृवर्तमानं व्यवहारिकचान्द्रमानेन स्वस्ति श्री प्रभवादिषष्ठ संवत्सराणां मध्ये श्री विश्वावसरा संवत्सरे उत्तरायणपुण्यकाले अस्याः ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे चवितिर्दम्यां वासरः भानुवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषनिविशिष्टायां शुभतिथौ श्रीमान् श्रीवरः गोत्रोद्भवस्य गोत्रोद्भवाय गौतमसगोत्रोद्भवस्य कुमारराजनामधेयस्य पन्नानामधेयस्य वृदासगोत्रोद्भवस्य वीरवेङ्कटसत्यनारायणामधेयस्य कुमारनामधेयस्य गार्गे गोत्रोद्भवस्य सत्यनारायणामधेयस्य पद्मानामधेयस्य सहस्रचन्द्रगोत्रोद्भवस्य जनार्दनामधेयस्य साहितेशनामधेयस्य कश्यपगोत्रोद्भवस्य दिलीपवर्णामधेयस्य जनकारगोत्रोद्भवस्य श्रीदेवीनामधेयस्य कार्तिकेयनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासनामधेयस्य वेङ्कटरामलक्ष्मीनामधेयस्य भरद्वाजगोत्रोद्भवस्य सत्यप्पानामधेयस्य राधानामधेयस्य रायपल्लगोत्रोद्भवस्य गोपीनामधेयस्य कोटवेलगोत्रोद्भवस्य महेश्वरनामधेयस्य हिरण्यं गोत्रोद्भवस्य कस्तूरनामधेयस्य वत्सगोत्रोद्भवस्य श्रीधरसमीरकुमारनामधेयस्य पल्लवीनामधेयस्य हरिचन्द्रनामधेयस्य भरद्वाजगोत्रोद्भवस्य वदजानामधेयस्य प्रमुदामोदरनामधेयस्य चण्डीश्वरगोत्रोद्भवस्य सुजातनामधेयस्य दीर्घधानामधेयस्य पैडिपालगोत्रोद्भवस्य रत्कुमारनामधेयस्य शिवगोत्रोद्भवस्य गणेशनामधेयस्य हरिजानामधेयस्य भरद्वाजगोत्रोद्भवस्य श्रीकान्तशर्मनामधेयस्य रविगलगोत्रोद्भवस्य सायवेङ्कटकुमारनामधेयस्य कवितानामधेयस्य गार्गेयगोत्रोद्भवस्य शेषगिरिनामधेयस्य बोम्मणिलगोत्रोद्भवस्य हिङ्गलसुब्बारविनामधेयस्य भद्रानामधेयस्य त्रिलक्षब्रह्मस्य गोत्रोद्भवस्य श्रीकान्तनामसत्यवतिनामधेयस्य ऋषिगलगोत्रोद्भवस्य ओं प्रकाशनामधेयस्य मीनानामधेयस्य धाकागोत्रोद्भवस्य नृदेशनामधेयस्य दुर्गानामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य अनिलकुमारशर्मनामधेयस्य सन्तोषलक्ष्मीनामधेयस्य शिवांशमानसादेवीनामधेयस्य देवालगोत्रोद्भवस्य शिवनागेश्वररावनामधेयस्य शिवकुमारनामधेयस्य वल्लुट्लगोत्रोद्भवस्य श्रीनिवासनामधेयस्य नृनामधेयस्य भरद्वाजगोत्रोद्भवस्य वेङ्कटगणाधररावनामधेयस्य ललितगान्धारनामधेयस्य नागेन्द्रगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य गोपालरावनामधेयस्य श्रीसाईगणेशनामधेयस्य भरद्वाजगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य रामलक्ष्मणनामधेयस्य काश्यपगोत्रोद्भवस्य सिद्धारामनामधेयस्य ज्योतिनामधेयस्य कुण्डलगोत्रोद्भवस्य विजयकुमारनामधेयस्य प्रभुपालगोत्रोद्भवस्य ब्रह्मनामधेयस्य नागवल्लीगोत्रोद्भवस्य गोविन्दराजनामधेयस्य विद्रुषगोत्रोद्भवस्य प्रवीणनामधेयस्य वाणीनामधेयस्य पुलवल्लगोत्रोद्भवस्य विष्णुवर्धननामधेयस्य पद्मस्कन्धनामधेयस्य पिडिवल्लीगोत्रोद्भवस्य रामबाबनामधेयस्य कौशिकगोत्रोद्भवस्य विजयलक्ष्मीनामधेयस्य श्रीवत्सगोत्रोद्भवस्य कृष्णानामधेयस्य मधुगोपालनामधेयस्य धनवल्लीगोत्रोद्भवस्य मधुष्णानामधेयस्य मधुरगोत्रोद्भवस्य प्रदीपनामधेयस्य चैतन्यानामधेयस्य वासवगोत्रोद्भवस्य अरुणगिरिप्रसादनामधेयस्य महालक्ष्मीनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य आदित्यनामधेयस्य स्वातीनामधेयस्य विश्वनाथगोत्रोद्भवस्य विश्वनाथशरणनामधेयस्य लक्ष्मीनामधेयस्य वसुदेवगोत्रोद्भवस्य विजयदुर्गारावनामधेयस्य वेदमाधुरीनामधेयस्य मुद्गलगोत्रोद्भवस्य वेङ्कटकलदुर्गारावनामधेयस्य गङ्गाभवानामधेयस्य कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासनामधेयस्य रमानामधेयस्य बलिपालगोत्रोद्भवस्य राममोहनसुभाषनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य वेङ्कटरामकृष्णनामधेयस्य लक्ष्मीनामधेयस्य काश्यपगोत्रोद्भवस्य राघवेन्द्ररावनामधेयस्य पन्नगोत्रोद्भवस्य गोपालनामधेयस्य कुन्दरानामधेयस्य सुमृतनामधेयस्य रासलगोत्रोद्भवस्य नारायणस्वामिनामधेयस्य हेममानामधेयस्य कौण्डिन्यगोत्रोद्भवस्य वेङ्कटरावनामधेयस्य वरदनामधेयस्य षोडशगोत्रोद्भवस्य नागराजनामधेयस्य देवानामधेयस्य कौण्डिन्यगोत्रोद्भवस्य राघवेन्द्रनामधेयस्य यमशब्दगोत्रोद्भवस्य बालाजीप्रसादनामधेयस्य लक्ष्मीनामधेयस्य जगलगोत्रोद्भवस्य वेङ्कटनागराजनामधेयस्य मानसानामधेयस्य सम्पूर्णगोत्रोद्भवस्य मोहननारायणनामधेयस्य पिडिपालगोत्रोद्भवस्य
तिलवन्रामनामधेयस्य कूर्मगोत्रोद्भवस्य नीलमानामधेयस्य यज्ञतेजस्विनामधेयस्य पशुपतिगोत्रोद्भवस्य शिवप्रसादनामधेयस्य उमादेवीनामधेयस्य आरलगोत्रोद्भवस्य रामादेवीनामधेयस्य गुरुवर्धनामधेयस्य आशरगोत्रोद्भवस्य सञ्जीवनामधेयस्य अर्चनानामधेयस्य गौरवसगोत्रोद्भवस्य ऋषिरामधेयस्य साण्डल्यसगोत्रोद्भवस्य श्रीनिवासशिरोमणनामधेयस्य भद्रवर्णनामधेयस्य नागेश्वरगोत्रोद्भवस्य सत्यनारायणनामधेयस्य महालक्ष्मीनामधेयस्य विष्णुकिशोरनामधेयस्य गौरवसगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य देवीकुमारनामधेयस्य नैलपालगोत्रोद्भवस्य सूर्यबाबुनामधेयस्य राजोनामधेयस्य हरिसगोत्रोद्भवस्य हरिशङ्करप्रसादनामधेयस्य गार्गीनामधेयस्य रसलेटगोत्रोद्भवस्य श्रीपवनकुमारनामधेयस्य दुर्गादेवीनामधेयस्य गोकुलगोत्रोद्भवस्य जगदीशनामधेयस्य तोडाकुलगोत्रोद्भवस्य मल्लयानामधेयस्य सुनीलगोत्रोद्भवस्य शिवानामधेयस्य विजयनामधेयस्य नागलगोत्रोद्भवस्य कार्तिकेयनामधेयस्य विरशुक्लगोत्रोद्भवस्य राजोनामधेयस्य विजयानामधेयस्य मण्डलयगोत्रोद्भवस्य राधानामधेयस्य ईश्वर्यानामधेयस्य गोत्रोद्भवस्य राममूर्तिनामधेयस्य दयाकुलगोत्रोद्भवस्य वेङ्कटपरावनामधेयस्य राजलक्ष्मीनामधेयस्य हतिकरन्नामधेयस्य शिवगोत्रोद्भवसङ्गम्मानामधेयस्य हरियाणासोपम्मानासावित्रिनामधेयस्य गोत्रोद्भवस्य मारुतीनामधेयस्य कल्लेगोत्रोद्भवस्य कोडेश्वरावनामधेयस्य कृष्णनीनामधेयस्य द्रवलगोत्रोद्भवस्य नरसिंहारावनामधेयस्य प्रथमानामधेयस्य चक्रवालगोत्रोद्भवस्य वेङ्कटनामधेयस्य हिमबिन्दनामधेयस्य सनातनगोत्रोद्भवस्य मणिनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य कुमारनामधेयस्य लक्ष्मीनामधेयस्य आश्वसगोत्रोद्भवस्य शर्मनामधेयस्य तनूजानामधेयस्य आश्वगोत्रोद्भवस्य गौतमनामधेयस्य गौतमगोत्रोद्भवस्य सूर्यनारायणनामधेयस्य सञ्जनीनामधेयस्य तोडाकुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य देवीनामधेयस्य पुष्पाकुलगोत्रोद्भवस्य वेङ्कटरमणय्यनामधेयस्य महादेवनामधेयस्य आश्वसगोत्रोद्भवस्य वासुदेवरावनामधेयस्य सनातननामधेयस्य वेङ्कटरामकृष्णस्वामिनामधेयस्य पडिवन्द्रगोत्रोद्भवस्य गोपीनामधेयस्य कृष्णानामधेयस्य आलवयगोत्रोद्भवस्य श्रीनिवासनामधेयस्य स्वामीश्वरामधेयस्य वामनपालगोत्रोद्भवस्य श्रीनिवाससायनाथनामधेयस्य प्रशान्तनामधेयस्य चिन्नल्लगोत्रोद्भवस्य साम्बशिवरावनामधेयस्य पद्मश्रीनामधेयस्य वडबालगोत्रोद्भवस्य सुरेशबाबुनामधेयस्य श्रीशानामधेयस्य हरदसगोत्रोद्भवस्य प्रभाकर्मनामधेयस्य वेङ्कटलक्ष्मीनामधेयस्य वडिबालगोत्रोद्भवस्य अप्पारामनामधेयस्य सर्वारामधेयस्य नवनीलगोत्रोद्भवस्य वेङ्कटनामधेयस्य नागलक्ष्मीनामधेयस्य भट्टवेलगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य नलिनीनामधेयस्य कश्यपगोत्रोद्भवस्य वेणुबाबुनामधेयस्य रामजीरामनामधेयस्य पराशरगोत्रोद्भवस्य रामकृष्णनामधेयस्य कृष्णानामधेयस्य पडेशलगोत्रोद्भवस्य ब्रह्मानन्दनामधेयस्य नागेश्वरनामधेयस्य नागलगोत्रोद्भवस्य राजशेखरनामधेयस्य विक्रमब्रह्मानामधेयस्य श्रीशैलगोत्रोद्भवस्य सन्तोषनामधेयस्य सुष्मादेवीनामधेयस्य बालकायगोत्रोद्भवस्य राजेन्द्रनामधेयस्य त्रिगोलगोत्रोद्भवस्य श्रीनिवासनामधेयस्य श्रीयुतनामधेयस्य उल्लुण्डगोत्रोद्भवस्य रविकुमारनामधेयस्य त्रिगुणामधेयस्य वृषभगोत्रोद्भवस्य वेङ्कटनामधेयस्य राजलक्ष्मीनामधेयस्य किरीटगोत्रोद्भवस्य विजयकुमारनामधेयस्य लक्ष्मीकान्तनामधेयस्य कंचल्लगोत्रोद्भवस्य सुब्बारामनामधेयस्य लक्ष्मीनामधेयस्य शिवगोत्रोद्भवस्य गोपीनामधेयस्य गणेश्वरनामधेयस्य सुवर्णगोत्रोद्भवस्य वीरभद्राचलनामधेयस्य नागवेन्द्रनामधेयस्य एकराजसगोत्रोद्भवस्य चिन्मयनामधेयस्य महाशङ्कररावनामधेयस्य काश्मीरगोत्रोद्भवस्य श्रीनिवासनामधेयस्य वेङ्कटनागबलवल्लनामधेयस्य शिवगोत्रोद्भवस्य काशनामधेयस्य एकम्मानामधेयस्य चन्द्रावलिगोत्रोद्भवस्य वेङ्कटनामधेयस्य मल्लिकानामधेयस्य गंगावत्रगोत्रोद्भवस्य सत्यनारायणकुमारनामधेयस्य वीरागोत्रोद्भवस्य सिद्धार्थनामधेयस्य वाणीनामधेयस्य कस्तूरगोत्रोद्भवस्य गोपालनामधेयस्य सरितानामधेयस्य मूर्धगोत्रोद्भवस्य नागवेङ्कटनामकृष्णनामधेयस्य शिवचन्द्रगुप्तनामधेयस्य उमामहेश्वरीदेवीनामधेयस्य कालिपालगोत्रोद्भवस्य नागेश्वररावनामधेयस्य जगदीशनामधेयस्य मार्कण्डेयगोत्रोद्भवस्य पद्मनाभनामधेयस्य ब्रह्मानामधेयस्य सूर्यकुलगोत्रोद्भवस्य जगदीशनामधेयस्य वेङ्कटादित्यशरकृष्णनामधेयस्य श्रीविद्यानामधेयस्य विष्णुगोत्रोद्भवस्य श्रीनिवासनामधेयस्य वरदलक्ष्मीनामधेयस्य भरद्वाजगोत्रोद्भवस्य यशकुमारनामधेयस्य नागश्रीमालिनामधेयस्य मणिमौलगोत्रोद्भवस्य साम्यनामधेयस्य श्रीदत्तनामधेयस्य श्रद्धगोत्रोद्भवस्य वेङ्कटनागरनामधेयस्य लक्ष्मीनामधेयस्य भरद्वाजगोत्रोद्भवस्य कृष्णारामनामधेयस्य जगन्नामधेयस्य नागलगोत्रोद्भवस्य भारतनामधेयस्य मारुतिप्रसादनामधेयस्य नागलगोत्रोद्भवस्य नारायणनामधेयस्य दीपानामधेयस्य भरद्वाजगोत्रोद्भवस्य श्रीनिवासनामधेयस्य शैलजानामधेयस्य नागेश्वरगोत्रोद्भवस्य राजबाबुनामधेयस्य कुमारनामधेयस्य अग्रवालगोत्रोद्भवस्य नागेश्वररावनामधेयस्य मञ्जरानामधेयस्य निकटगोत्रोद्भवस्य रामरेड्डिनामधेयस्य नागज्योतिनामधेयस्य हरिसगोत्रोद्भवस्य गोपालकृष्णमूर्तिनामधेयस्य अक्षयन्द्रगोत्रोद्भवस्य रजनीकृष्णनामधेयस्य गिरानामधेयस्य भरद्वाजगोत्रोद्भवस्य सुब्रह्मण्यनामधेयस्य नागकृष्णाम्बानामधेयस्य रविबालगोत्रोद्भवस्य किरण्नामधेयस्य कोडीश्वरनामधेयस्य वैबालगोत्रोद्भवस्य नागेश्वररावनामधेयस्य छायावतनामधेयस्य
रवट्टगोत्रोद्भवस्य मल्लेशनागनामनेस्य मद्रेशगोत्रोद्भवस्य चन्द्रिकानामधिन्ननामनेस्य शतगोदा पोषकोलगोत्रोद्भवस्य वेङ्कटरमेशबाबुनामनेस्य नागसंध्यानामनेस्य जासनामनेस्य ईश्वरगोत्रोद्भवस्य सुब्रह्मण्यनामनेस्य तत्करनामनेस्य नरदगोत्रोद्भवस्य रघुरामशर्मनामनेस्य श्रीवैष्णवनामनेस्य वैशुद्रगोत्रोद्भवस्य निर्मलानामनेस्य श्रीनिवासनामनेस्य वैशुद्रगोत्रोद्भवस्य वेङ्कटरघुरामनामनेस्य भावनामनेस्य शङ्खगोत्रोद्भवस्य श्रीनिवासरामनामनेस्य सिन्धुजानामनेस्य मण्डलगोत्रोद्भवस्य रमेशनामनेस्य अनुषानामनेस्य आग्रेयगोत्रोद्भवस्य सत्यनारायणनामनेस्य ज्योत्स्नानामनेस्य आर्कलगोत्रोद्भवस्य कृष्णकान्तरेड्डिनामनेस्य मेधानामनेस्य बालकायगोत्रोद्भवस्य राजेन्द्रनामनेस्य लक्ष्मीनामनेस्य मार्कण्डेयगोत्रोद्भवस्य मधुसूदनरामनामनेस्य नरसिंहहरिनामनेस्य मण्डेशन्दननामनेस्य सहकुटुम्बानां तुलसाकुलगोत्रोद्भवस्य सुधाकरनामनेस्य सुजातानामनेस्य श्रीवत्सगोत्रोद्भवस्य वरदेकृष्णनामनेस्य श्रीलक्ष्मीनामनेस्य वेलकायगोत्रोद्भवस्य सत्यनारायणनामनेस्य सनदनामनेस्य सहकुटुम्बानां वेलपालगोत्रोद्भवस्य नीलमामनामनेस्य सनदनामनेस्य कौण्डिन्यगोत्रोद्भवस्य सुवर्णगोत्रोद्भवस्य ईश्वरनामनेस्य सुवर्णगोत्रोद्भवस्य नरसिंहराजनामनेस्य रत्नसगोत्रोद्भवस्य जयप्रसादनामनेस्य मञ्जलानामनेस्य वरुणगोत्रोद्भवस्य रघुवाकनामनेस्य पद्मनाभनामनेस्य कौण्डिन्यगोत्रोद्भवस्य मनोजकुमारगौडनामनेस्य नावलगोत्रोद्भवस्य दुर्गारामनामनेस्य धनलक्ष्मीनामनेस्य कौण्डिन्यगोत्रोद्भवस्य दुर्गणेशनामनेस्य गोत्रगोत्रोद्भवस्य बालकृष्णनामनेस्य कलिकपालगोत्रोद्भवस्य नवीनामनेस्य लक्ष्मीनामनेस्य पटक्षणगोत्रोद्भवस्य नागेश्वरनामनेस्य लक्ष्मीकुमारनामनेस्य देशगोत्रोद्भवस्य सम्पतनामनेस्य सुजातानामनेस्य कौण्डिन्यगोत्रोद्भवस्य ईश्वरनामनेस्य मुक्ताजमेघनामनेस्य श्रीनिवासस्य सहकुटुम्बानां यजमानस्य शिवगोत्रोद्भवस्य मुक्ताजमेघनामनेस्य महद्देवोनामनेस्य सहकुटुम्बानां वेलपालगोत्रोद्भवस्य रघुपतिरावनामनेस्य ईश्वरीयवनेनामनेस्य विराट्लगोत्रोद्भवस्य नागशक्तिदीक्षितनामनेस्य श्रीपालगोत्रोद्भवस्य श्रीनिवासनामनेस्य विजयलक्ष्मीनामनेस्य तेजर्लगोत्रोद्भवस्य भानप्रसादनामनेस्य योगीनामनेस्य भार्गवसगोत्रोद्भवस्य नरेन्द्रभार्गवनामनेस्य मधुरालगोत्रोद्भवस्य वेङ्कटेश्वरनामनेस्य दुर्गाप्रसादनामनेस्य सत्यरामलक्ष्मणामनेस्य सुनीलगोत्रोद्भवस्य नागम्मानामनेस्य सत्यम्मानामनेस्य निर्लगोत्रोद्भवस्य विश्वनाथनामनेस्य भक्तप्रसादनामनेस्य दीप्तिनामनेस्य श्रीवत्सगोत्रोद्भवस्य आदित्यनागेश्वरनामनेस्य अनन्तलक्ष्मीनामनेस्य नाथगोत्रोद्भवस्य वेङ्कटेश्वरदुर्गाप्रसादनामनेस्य सत्यरामलक्ष्मीनामनेस्य धरणीलगोत्रोद्भवस्य सौम्यानामनेस्य राजेश्वरीनामनेस्य आगसेनगोत्रोद्भवस्य सत्यनारायणनामनेस्य गोविन्दनामनेस्य आयगोत्रोद्भवस्य पाण्डुनामनेस्य शारदानामनेस्य काशीविश्वेश्वरगोत्रोद्भवस्य नागसायकरनामनेस्य नागबलिमीनाक्षीनामनेस्य वसिष्ठसगोत्रोद्भवस्य चन्द्रशेखरनामनेस्य राजेश्वरनामनेस्य हरिगोत्रोद्भवस्य निरीश्वरध्वजनामनेस्य नागहायकनामनेस्य कौण्डिन्यसगोत्रोद्भवस्य अजयगानश्रीहरि दत्तात्रेयशर्मनामनेस्य चित्रकान्तनामनेस्य जपमालगोत्रोद्भवस्य जितेन्द्रनामनेस्य शेषरत्ननामनेस्य रघुकुलगोत्रोद्भवस्य सूर्यनामनेस्य हरिनामनामनेस्य वेलपालगोत्रोद्भवस्य धनिकारायणामनेस्य लावण्यानामनेस्य काशकसगोत्रोद्भवस्य रामकृष्णनामनेस्य जयप्रदनामनेस्य कौण्डिन्यसगोत्रोद्भवस्य श्रीहरिनामनेस्य चन्द्रकान्तनामनेस्य सहकुटुम्बानां कलिकुलगोत्रोद्भवस्य सत्यनारायणनामनेस्य ललितानामनेस्य श्रीवत्सगोत्रोद्भवस्य कुमारशर्मनामनेस्य प्रवीणकुमारशर्मनामनेस्य कौण्डिन्यसगोत्रोद्भवस्य मोहनवंशीशर्मनामनेस्य नागचातुर्यनामनेस्य नन्दजलगोत्रोद्भवस्य हेमकृष्णकुमारनामनेस्य मानसानामनेस्य रत्नसरमणगोत्रोद्भवस्य शुभलाभनामनेस्य मुक्तयाचारनामनेस्य रामल्लेश्वरनामनेस्य समकुटुम्बानां पालकायगोत्रोद्भवस्य भुवनेशनामनेस्य स्वारीनामनेस्य परिषदगोत्रोद्भवस्य नागवेङ्कटरमेशनामनेस्य सुब्बलक्ष्मीनामनेस्य श्रीनिवासस्य कुत्सगोत्रोद्भवस्य हरीन्द्रनामनेस्य वासुलक्ष्मीनामनेस्य गङ्गाभवानामनेस्य रेचलगोत्रोद्भवस्य भारतप्रमोदनामनेस्य ज्योतिनामनेस्य भयपालगोत्रोद्भवस्य आदिनारायणनामनेस्य वीरग्रहनामनेस्य दयालगोत्रोद्भवस्य रणगोरकृष्णनामनेस्य मोहननामनेस्य नागवेङ्कटप्रसादनामनेस्य समर्थनामनेस्य पुरुषोत्तमनामनेस्य
नागुलगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य हेमलतनामधेयस्य श्रीनिधिप्रियनामधेयस्य दक्षब्रह्मर्षिगोत्रोद्भवस्य मरीकृष्णनामधेयस्य आदिलक्ष्मीनामधेयस्य वामनपालगोत्रोद्भवस्य अरविकान्तनामधेयस्य पार्वतीनामधेयस्य उत्पलगोत्रोद्भवस्य वीरमाधवनामधेयस्य वीरेन्द्रियनामधेयस्य अखिलपालगोत्रोद्भवस्य साईनामनामधेयस्य योगितानामधेयस्य दशरथगोत्रोद्भवस्य श्रीनिवासनामधेयस्य कैलपालगोत्रोद्भवस्य दलेन्द्रनामधेयस्य आग्नेयगोत्रोद्भवस्य देवकीसदर्शनामधेयस्य कप्पागर्षगोत्रोद्भवस्य जयकुमारनामधेयस्य कौशगोत्रोद्भवस्य रविशङ्करनामधेयस्य अन्वेश्वरगोत्रोद्भवस्य अप्पारावनामधेयस्य सुवर्णसगोत्रोद्भवस्य आदिशङ्करमहाभक्तनामधेयस्य शरत्प्रसादनामधेयस्य सुकन्नप्रगोत्रोद्भवस्य श्रीरामधेयस्य ब्रह्मर्षगोत्रोद्भवस्य रघुकान्तकार्तिकनामधेयस्य विष्णवेनामधेयस्य श्रीवत्सगोत्रोद्भवस्य रमेशनामधेयस्य सन्दनेनामधेयस्य पद्मनाभगोत्रोद्भवस्य महेन्द्रवामनामधेयस्य श्रीनामधेयस्य गन्धर्वगोत्रोद्भवस्य कृष्णनामधेयस्य कृष्णवर्णनामधेयस्य श्रीवल्लभगोत्रोद्भवस्य रमेशकुमारनामधेयस्य सप्तानामधेयस्य नीलगोत्रोद्भवस्य रविकुमारनामधेयस्य वेणुकालगोत्रोद्भवस्य सप्तारावनामधेयस्य भरद्वाजगोत्रोद्भवस्य कलानामधेयस्य श्रीरामनामधेयस्य श्रीलकुलगोत्रोद्भवस्य वैकुण्ठप्रसादनामधेयस्य इन्द्रनामधेयस्य वैपालगोत्रोद्भवस्य गोविन्दनामधेयस्य वेङ्कटपद्मनाभनामधेयस्य मोहननामधेयस्य साईकुमारनामधेयस्य श्रीलकुलगोत्रोद्भवस्य वैकुण्ठप्रसादनामधेयस्य इन्द्रनामधेयस्य रामालगोत्रोद्भवस्य वेणुगोपालनामधेयस्य कलिकानामधेयस्य श्रीचरणनामधेयस्य मोहद्गर्यगोत्रोद्भवस्य कुमारप्रसादरावनामधेयस्य वज्रकुमारनामधेयस्य सहगुणप्राणानागेश्वरगोत्रोद्भवस्य सप्पन्ननामधेयस्य वरलक्ष्मीनामधेयस्य रेजलगोत्रोद्भवस्य गिरिधरनामधेयस्य नीलनामधेयस्य राधागन्धशरगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य ईश्वर्यानामधेयस्य धरावतगोत्रोद्भवस्य उत्तमनामधेयस्य भौमक्कनामधेयस्य प्रदेशगोत्रोद्भवस्य महेशगुप्तनामधेयस्य राजेश्वरनामधेयस्य वसुदेवगोत्रोद्भवस्य कुमारलक्ष्मीनामधेयस्य नरसिंहजगन्नामधेयस्य आरुणामलगोत्रोद्भवस्य श्रीकुमारनामधेयस्य लक्ष्मीनामधेयस्य गरुडगोत्रोद्भवस्य नीलनामधेयस्य रेणुकानामधेयस्य कैलपालगोत्रोद्भवस्य आध्यानामधेयस्य अधिकानामधेयस्य रेचलगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य असनानस्य नीर्यालगोत्रोद्भवस्य विजयकुमारनामधेयस्य नागशिरीशानामधेयस्य सरस्वतीगोत्रोद्भवस्य विजयेन्द्रसागरनामधेयस्य रथानामधेयस्य ईशानामधेयस्य नागुलगोत्रोद्भवस्य सत्यरावनामधेयस्य राजानामधेयस्य चित्रगोत्रोद्भवस्य कुमारनामधेयस्य बसरेगोत्रोद्भवस्य श्रीनामधेयस्य समरनामधेयस्य वेदनोलगोत्रोद्भवस्य ओवरनामधेयस्य लक्ष्मीनामधेयस्य हरदसगोत्रोद्भवस्य पद्मनाभनामधेयस्य महेन्द्रनामधेयस्य विष्णुगोत्रोद्भवस्य नीलकुमारनामधेयस्य ज्योतिनामधेयस्य वैपालगोत्रोद्भवस्य प्रसादनामधेयस्य पूर्णानामधेयस्य कैलपालगोत्रोद्भवस्य सत्यभामनामधेयस्य सत्यमेनामधेयस्य वरुणमालगोत्रोद्भवस्य कुमारनामधेयस्य गोविन्दगोत्रोद्भवस्य भरतकुमारनामधेयस्य नितानामधेयस्य श्रीवत्सगोत्रोद्भवस्य सोमेश्वरनामधेयस्य उषानामधेयस्य शङ्करगोत्रोद्भवस्य तापन्नामधेयस्य लक्ष्मीनामधेयस्य कंचलगोत्रोद्भवस्य राजारमेशनामधेयस्य ज्योत्स्नानामधेयस्य गन्धशरगोत्रोद्भवस्य श्रीमन्नारायणनामधेयस्य श्रीदेवीनामधेयस्य नागदत्तसायनामधेयस्य दीर्घायुष्गोत्रोद्भवस्य साईरामदुर्गेनामधेयस्य मेघनानामधेयस्य उत्पलगोत्रोद्भवस्य वेङ्कय्यनामधेयस्य रामाञ्जनेयनामधेयस्य वैदेवीरमनामधेयस्य भारतवर्षगोत्रोद्भवस्य नीलानामधेयस्य सप्तानामधेयस्य ऋतिकानामधेयस्य गोत्रोद्भवस्य धरानामधेयस्य गणेशनामधेयस्य राजेशनामधेयस्य चन्द्रावरगोत्रोद्भवस्य इन्द्रनामधेयस्य अल्लूरिनामधेयस्य पराशरगोत्रोद्भवस्य काशीन्द्रपूर्णामधेयस्य कृष्णचैतन्यनामधेयस्य मनोहरगोत्रोद्भवस्य रत्नवल्लीप्रसादनामधेयस्य ललिकानामधेयस्य विष्णुगोत्रोद्भवस्य श्रीनिवासरावनामधेयस्य शैलजानामधेयस्य वेणुगोत्रोद्भवस्य चन्द्रयानामधेयस्य दुर्गम्मानामधेयस्य औरण्यमहामृगोत्रोद्भवस्य जनमेजनामधेयस्य रूपानामधेयस्य मार्कण्डेयगोत्रोद्भवस्य मल्लिकानामधेयस्य धनञ्जयगोत्रोद्भवस्य श्रीनिवासनामधेयस्य सुन्दरकुमारनामधेयस्य नकुलगोत्रोद्भवस्य देवनामधेयस्य स्वातिनामधेयस्य शिवगोत्रोद्भवस्य जोगानामधेयस्य विजयकृष्णनामधेयस्य गोविन्दगोत्रोद्भवस्य वेङ्कटनामधेयस्य कौण्डगोत्रोद्भवस्य भरतकुमारनामधेयस्य नन्दिकानामधेयस्य गोत्रोद्भवस्य कृष्णनामधेयस्य कैलपालगोत्रोद्भवस्य प्रसादनामधेयस्य अन्नपूर्णानामधेयस्य कैलपालगोत्रोद्भवस्य सत्यभामनामधेयस्य देवीनामधेयस्य कैलपालगोत्रोद्भवस्य श्रीनिवासनामधेयस्य शिवरामकृष्णनामधेयस्य कपटनामधेयस्य श्रीकान्तनामधेयस्य मेघनानामधेयस्य विष्णुगोत्रोद्भवस्य शैलीनामधेयस्य सारिणानामधेयस्य नवलगोत्रोद्भवस्य वीरानामधेयस्य गौरीनामधेयस्य पवनगोत्रोद्भवस्य विजयनामधेयस्य सुन्दरगोत्रोद्भवस्य नृसिंहाचलनामधेयस्य शिवगोत्रोद्भवस्य वेङ्कटेशनामधेयस्य सुन्दरनामधेयस्य वृन्दारगोत्रोद्भवस्य चैतन्यनामधेयस्य यत्कुलगोत्रोद्भवस्य शिरीशानामधेयस्य गोत्रोद्भवस्य नागेश्वरनामधेयस्य
Ibrahim Lagotra Dhasa Vishnavesa Monosai Shravesa Naglagotra Sandeep Namadeswa Namasin Naglagotra Sandeep Namadesa Durgamma Namadesya Ishtagotra Gasavan Govan Namadesa Rajesh Namadesya Gadavagotra Sarvag Namadesya Shobha Namadesya Uchagotra Snehavaraj Namadesya Aparna Namadesya Nagbhala Gotra Veervana Namadesya Namadesya Vishal Namadesya Shroga Namadesya Kadagotra Sneha Namadesya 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 Satya Namadesya Veera Namadesya Nagara Shroga Sarvajana Namadesya Namadesya Logotra Simha Shri Namadesya Parajana Gotra Shabasar Namadesya Parmaneshwar Namadesya Gotra Saivani Namadesya Vishnu Namadesya Puranya Gotra Sajaval Namadesya Rajeshwar Namadesya Sahabadum Bhana Sahavandavana Sahavaktabodinana Asya Iramarasya Kshemasthaive Dhaive Vijaya Abhaya Ayurarogya Aishwarya Viruddhatho Dharmartheshwarya Mokshvidravida Parapurusharthasiddhartho Ishtakamyarthavasiddhartho Naroramanavachchavarasiddhartho Yadamanasya Unnadayurarogyavarasiddhartho Yadamanasya Yevarena Rigyayogidavarasiddhartho Dhanakaivavatvahanasteshwaryaviruddhartho Kumaraskumarya Udyoga Adhikara Vidyayogidavarasiddhartho Atyanta Sraddhameva Gnanashakyogidavarasiddhartho Ishtavaraha Ishtakanyavalapraptidvara Shikrameva विवाह योगिदावरसिद्धर्थो भूसम्बन्धितदोषकीटपरिहारवरसिद्धिद्वारा उन्नतमहिरारोगिदावरसिद्धर्थो उन्नतव्यापाराभिवृद्ध्यर्थो श्रीवाराहीदेवतायै नमो नमः गुप्तवरारात्रि महोत्सवसन्दर्भे चतुर्थदिवसे वाराहीदेवतपूजां च करिष्ये